शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। अस्य धीरदौत्राज्ञा परिषद्या परशतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। व्यासं वसिष्ठतारं शक्रेः पौत्रमर्कशं पराशराच्युतं वन्दे शुकतातं तपोनिधं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वसिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सद्गुरुरूपाय विष्णवे सर्वजिविष्णवे यस्य स्मरेण मात्रेण जन्मसंसारबन्धनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। शिवशपायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनान् पुनर्विभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं व्याप्यं परायणं स्तुवन्तः कं कर्म च तः प्राप्नुर्मनर्वाः शुभं। को धर्माः सर्वधर्माणां भवतः परममतः की जपमुचित जन्तुर्जन्म संसारबन्धनात्। श्रीभीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नः सहस्रेण पुरुषः सततस्थितः। त्वमेव चार्च नित्यं भक्त्या पुरुषवेयं ध्यायन् स्तुवन् मयसच्च यजमानस्तेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखातिको भवेत्। ब्राह्मणं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महादभूतं सर्वभूतभवद्वाम् एष मे सर्वधर्माणां धर्मोऽधीतमो मतः। यद्भक्त्या पुण्डरीकाक्षं स्तवरचन्दरः सदा परं यो महतेजः परं यो महतपः परं यो महद्ब्रह्म परं यः परायणः। पवित्राणां पवित्राणां च मङ्गलं दैवतानां च भूतानां व्ययः पिता यतः सर्वाणि भूतानि भव्यत्यादियुगागमे। यमिश्च प्रलयं यान्ति पुनरैव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णूनां सहस्रमेषु पापयापहं यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषीणां सहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्ठाप् तथा देवो भगवान् देवकीसुतः अमृतानां शुक्रो बीजं शक्तिदेवकीनन्दनः त्रिसामाहृदयान्तस्य शान्तार्थे विनियुज्यते। विष्णुं जिष्णुं महाविष्णुं प्रभुविष्णुं महेश्वरम् अनेकरूपदत्तानं नमामि पुरुषोत्तमम्। शान्तकारं भुजगशयनं पद्मनाभं सुरेशं विश्वकारं गगनसदृशं मेघवर्णशुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगीहृदयानकनक्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। ॐ विष्णुं विष्णुभटद्वारो भूतभव्यभवत्प्रभुः भूतकृतो भूतभावभूतात्मा भूतभावनः हुतात्मा परमात्मा च मुक्तात्मा परमागतिः अव्ययः पुरुषसाक्षी क्षेत्रक्षर एव च। योगो योगविदन्नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वशिवसंस्थानो भूतादिनिर्व्ययः सम्भवो भावनो भर्ता प्रभः प्रभुरीश्वरः स्वयं शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातृत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्तवशः स्थविष्टः स्थविरो ध्रुव्यः अग्रा
प्रायः शाश्वतः कृष्णोरिताक्षः प्रददनः प्रभूत स्त्रीकुबद्धां पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतित्ववान् सुरेशं शर्म विश्वरेतः प्रजभवः अह संवत्सरो व्यालः प्रत्यसर्वदर्शनः सर्वेश्वर सिद्ध सिद्ध सर्वाधिरचित्तः तुषाकपीरमेयात्मा सर्वयोग विनिश्चितः वसु वसुमनस्य सत्यसमात्मा समितः सत्यमः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषभद्रो बहुशीरा बभ्रुविश्वयोनि शुचिश्रिवाः अमृतशाश्वत संस्थानो वरारोहो महातपाः सर्वाङ्गस्य विस्वर्भानो विस्वर्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदविद लोकाध्यक्ष सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्वेव चतुर्दष्ट चतुर्भुजः राजिष्णु भोजनयुक्तः भोक्ता सहिष्णु जगद्विजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुर्मुक्सुचुर्जितः अतीन्द्रस्य सर्वः सर्वभूतात्मा नियमो यमः वेदो वेद्य सदा योगी वीरः माधव मधुः अतीन्द्रियो महामायो महोत्सवो महाबलः महाबुद्धि महावीर्यो महाशक्ति महाकृतिः अनिर्देश्य वपुः श्रीमान् मे आत्मा महाङ्घ्रिकभूत महेश्वासो महीभर्ता श्रीनिवासन्तागतिः अनिरुद्धो सुरानन्दो गोविन्दो गोविन्दापतिः मरीचिर्जनमनो हंससुपर्णो भुजगोत्तमः हिरण्यनाभ भस्मसुतपाः पद्मनाभ प्रजापतिः अमृत सर्वदुःखसन्धाता सन्धिमानस्थिरः हर्षो दुष्यमशास्ता विष्णुतात्मा सुरारिः गुरुतमो धाम सत्य सत्य पराक्रमः निमिषो निमिषसत्त्वी वास्पुस्तुदारधिः अग्रणी सहस्रमुद्धा विश्वात्मा सहस्राक्ष सहस्रपाद आवर्तनो निरुद्धात्मा संवृतस सम्रदर्दनः महासवर्तको वैननीलो धरणीधरः सुप्रसादः प्रसन्नात्मा सत्कर्ता सत्कृतसाधु जनर नारायणः असंख्यो प्रमेयात्मा विशिष्ट शिष्टशुचिः सिद्धार्थ सिद्धसंकल्प सिद्धि सिद्धि स्वादनः रुषायी वृषभो कृष्णपर्वा वृषधरः वर्धनो वर्धमाश्चर्ययुक्तश्रुतिसाकरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुरवसुः नैकरूपो भृदुः श्रीपृष्ठप्रकाशनः ओजस्तेजो धृतिधरः रुद्रष्टाक्षरो मन्त्रचन्द्राशु भास्करदत्तिः अमृतांशुभो भानुः शशिबिन्दुसुरेश्वरः औषधं जगत् सेतुसत्यधर्मपराक्रमः भूतभव्य भुवननाथः पवनः पवननदः कामः कामकान्तः कामः कामप्रदः प्रभुः युगादिगृहुगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रचित्तः इष्टो विशिष्टः शिष्टेशः शिखण्डिनो शूरुषः क्रोधः कृत्कर्ता विश्व अच्युतः प्रथितः प्राणः प्राणदवासवानुजः अपानिर्दिष्टं प्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो धुर्यवर्गवायुवाहनः वासुदेवो ध्रुववान् अशोकस्तारनस्तारः शैलशूरजनेश्वरः अनुकूलः शतावर्तः पद्यनिवेशनः पद्यनाभो अरविदाक्षः पद्यगतः शरीरभूतः महारथिरुद्धूतात्मनाक्ष गरुडध्वजः अतुलशर्भो भीमसमयज्ञः हरिहरिः सर्वलक्षणलक्षणं लक्ष्मणः समञ्जितः विक्षरो रोहितो मार्गो हेतो दामोदरसः महीधरो महाबाहो वेगवान् अमिता
उद्भवः शोभनो देवः शिवगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गुह्यः व्यवसाय व्यवस्थानः संस्थानः स्थानध्रुवः परिप्रियः परमेष्टतुष्टपुष्टः पुष्टसुभीक्षणः रामो विरामो वीर्यो मार्गो नयो नयः वीरशक्तिमन्ता श्रेष्ठो धर्मधर्मदत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः ब्रह्मः पृथुः हिरण्यगर्भो शतव्याप्तो क्षतजः ऋतु सुदर्शनः कालः परमेष्टि परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो दक्षिणः विस्तारस्थानः प्रमाणं बीजवेयम् अनिर्विन्यासाविष्टो धर्मयुतो महामकः नक्षत्रनेमि नक्षत्री श्यामः श्यामसंमिहनः यज्ञयुजो नैषच्च क्रन्तुसन्तावतिः सर्वदर्शी मुक्तात्मा सर्वज्ञानमुक्तः तस्य सुमतस्य शुष्मः सुभगस्य सुखदस्य सुहतः मनोहरो जितक्रोधो वीरभावविदारणः स्वापन स्वशो वशो व्यापी नैकात्मा नैकर्मकृत वत्सलो वत्सलो वस्सी रत्नगर्भो धर्मदूतधर्मदूतधर्म सदसक्षरं शरणं सदसक्षरं सक्षरम् अभिज्ञातं शास्त्रो विधाता कृतलक्षणः गभस्तनेमि स्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो उत्तरो गोपतिर्भोक्ता ध्यानमग्यमः पुरातनः शरीरभूता भूभोक्ता कपिलो गुरुदक्षिणः सोमो मृतः सोमः पुरुञ्जितः सप्तमः विनयो जय सत्यसन्धो दार्शः समीपो विनयिता साक्षी मुकुन्दो मित विक्रमः अम्बो निधिरन्नात्मा महन्दोऽधीशय टङ्कः अजो ममार्य स्वबाह्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दसत्यधर्माद्रि महर्षिः कपिलाचार्य चतुर्मेधनिपतिः त्रिपदस्त्रीशाध्यक्षो महाशिवः कृतान्वितः महावराहो गोविन्द सुषेणः कनकान्दी गय्यो गुण्मेरो गणः गुप्तचक्र वेदास्य संवचितः कृष्णादुरसन्तोषः वरुणो वारुणः यक्षः पुष्कराक्षः महात्मनः भगवानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहिष्णुः सुधन्वा खण्डपरशुद्राणो द्रविडप्रदः द्रिविस्फुकव्यासो वाजपतियोनिजः त्रिसामा सामगस्यं निर्वाणं भेषजं विशक संन्यासकृच्छ मनशान्तो निष्ठा शान्तिभाङ्गः शान्तिदस्पष्टा कुमुदः कुवलेशयः गौहितो गोपतिं भक्ता वस्त्रभाक्षो वशक्रियाः अनिर्वटे निरुतात्मा संशिष्टा श्रीमभिक्षुवः श्रीवक्षः श्रीवासः श्रीपतिः श्रीधः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयतरः स्वक्षसङ्गो शन्धुनन्दो ज्योतिर्गणेश्वरः विजयतात्मा विजयात् संशयस्य सर्वथा चक्षुरनिश शाश्वतस्थिरः भूषयो भूषणो भूतिभिक्षुनाशनः अर्च्यमानर्चितः कुम्भो विशुषात्मा विशोधनः अनिरुद्धो प्रतिरतः प्रद्युम्नः कालनेमिः वीरेशो विश्वजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशवः हरिः कामदेवः कामपालः कामिकान्तकृतगणः अनित्यशो अनन्तो धनञ्जयः ब्राह्मणो ब्रह्मकृद्ब्रह्मा ब्रह्मावर्धनः ब्रह्मवेद ब्राह्मण्य ब्रह्मे ब्राह्मण्य ब्राह्मणप्रियः महाक्रमो महाकर्म महाक्रतुः महावचः महायज्ञ महाहविः स्तव्यस्तवप्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पुरहिता पुण्यः कीर्तिरमणायः मनोज वस्तुकरो वसुरेता वसुप्रदः वसुप्रदो वसुदेवो वसुमनः
सद्गतिस्य संस्कृतिस्य सत्ता सद्बुद्धिस्य सत्यपरायणः शूरसेनो यधिष्ठिरश्च सन्निवासः सुयामनः भूतावासो वासुदेवः सुवर्णनिलयो नभः दर्पः दर्पतो दुत्तो दुर्धरो पराजितः विश्वमूर्ति महामूर्ति वित्तमूर्ति मूर्तिमान अनेकमूर्ति व्यक्तः शतमूर्ति शतनामः एको नैकस्तवः कमः किम यद्यपदनुमः लोकनाथो लोक सुवर्णवर्णो हेमांगो वराहश्च नानन्दी वीरः विषमशनः हुताच्युतचलः अमानि मानदो मान्य लोकस्वामी त्रिलोकभूक सुमेधा मेधजो धनी तेजोजुषो दुर्धरः सर्वशस्त्रान्वितान्वरः प्रग्रहो निग्रहो व्यङ्ग्यो नैकशंसो गदाग्रजः चतुर्मुखी चतुर्बाहु चतुर्भुज चतुर्गतिः चतुरात्मा चतुर्समावतो निर्वेतात्मा दुर्जयो दुर्विक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभांगो लोकसारः तुस्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृताकर्मा उद्भव सुंदर सुंदो रत्ननारो सुलोचना अर्को गजानन शंभु जयंत सर्वविजयी सुवर्णबिंदु शोभं सर्वभागेश्वरः महाहदो महागतो कुमुद कुंदरः कुंदः पर्जन्यः पाणनिलः अमृताश्वपो मृतवतु सर्वज्ञ सर्वतोमुखः सुलभः शुष्मव्रतसिद्धः शत्रुचित्रापनः न्यवृतंबरो अश्वस्तना निशु सहस्राची सप्तजीय सप्तसाधन सप्तवाहन अमनवीरनवचित्तभयनाशनः अनुभवः स्थूलो गुणमहान् अकृतः सप्तसस्य प्राङ्वशोहारवृद्धो धीतो योगी योगीश सर्वकामदः आश्रमः श्रमणः श्यामः सुपर्णवैवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजित सर्वसो नियत सत्यवान सात्विक सत्य सत्यधर्म परायणः अभिप्राय प्रियहर्यो प्रियप्रीतिवर्धनः विहाय सगति ज्योतिषुरुचित विघ्निभिः रविविवर्जनः सूर्य अनन्तो भूतन्भूतन्नन्तः सुखदो नैकजग्रजः अनिर्निम्य सदामर्षि लोकाधिष्ठानाद्भुतः सनातः सनातनः कपिल कपिरभय स्वस्ति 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 कृतः स्वस्ति भूप स्वस्ति दक्षिणः औरेन्द्र कुंडली चक्रे विक्रमशासनः शब्दाधिक शब्दसः शिशिर सर्वरीतः अक्रूरः पेशो दक्ष दक्षिणः दक्षिणावरः विदर्तमो वित्तभय्य उत्तरो दुस्तिः पुण्यः दुःसप्शनाशनः मीढारक्षणसन्तो जीवनः परस्थितः अनन्तरूपो अनन्तशी चित्तमन्ये भयाभयः चतुर्स्र गम्भीरात्मा विदिश अनादिभूर्भुवस्वः लक्ष्मीर्षिरो ऋष्यगन्धः जननो जन्मादिभीमो भीमपराक्रमः आधार निलयो धाता पुष्कहास प्रजागरः ऊर्ध्वङ्गः सप्तचारः प्राणदः प्रमाणं प्राणनिलयः प्राणवत्तात्मजीवनः तत्त्वं पृथिविलेखकः जन्ममृत्युजरादिकः भूर्भुवस्वः सहस्रासार सविता प्रपितामहः यज्ञ यज्ञ कृगज्ञ यज्ञ साधनः यज्ञान्तः पुण्यमुन्नाद एव च आत्मयोनि स्वयं जातो वैखानसामगानयनः देवकीनन्दन प्रष्टा क्षितिज पापनाशनः भ्रूनन्दकी चक्री शाण्डगा गदाधरः रताङ्गपाणि शोभ्यं सर्वप्राणायुधः सर्वप्राणायुध ॐ नमः इति वनमाली गतिशांति शंति चक्रनंदकी श्रीमान्नारायण वासुदेव अभिरक्षतु श्रीवासुदेव अभिरक्षतु ओम नमः इति वनमाली गतिशांति